चरकसंहिता सूत्रस्थानं त्रयोदशोऽध्यायः। स्नेहाध्यायः। अथातः स्नेहाध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। सांख्यैः संख्यातसंख्येयैः सहासीनं पुनर्वसुं जगद्धितार्थं पप्रच्छ वह्निवेश स्वसंशयम्। किं योनयः कति स्नेहाः के च स्नेहगुणाः पृथक् कालानुपाने के कस्य कति काश्च विचारणाः कति मात्राः कथं मानाः का च केषूपदिश्यते कश्च केभ्यो हितः स्नेहः प्रकर्षः स्नेहनेचकः स्नेह्या के न च स्निग्धा स्निग्धातिस्निग्धलक्षणम् किं पानात् प्रथमं पीते जीर्णे किंच हिताहितम् के मृदुक्रूरकोष्ठाः का व्यापदः सिद्धयश्च काः अच्छे संशोधने चैव स्नेहे का वृत्तिरिष्यते विचारणाः केषु योज्या विधिना केन तत्प्रभो स्नेहस्यामितविज्ञानज्ञानमिच्छामि वेदितुम्। अथ तत्संशयच्छेत्ता प्रत्युवाच पुनर्वसुः स्नेहानां द्विविधा सौम्य योनिः स्थावरजङ्गमा। तिलः प्रियालाभिषुकौ बिभीतकश्चित्राभयैरण्डमधुकसर्षपाः कुसुम्भबिल्वारुकमूलकातसी निकोचकाक्षोडकरैश्च शिग्रुकाः स्नेहाशयाः स्थावरसंज्ञितास्तथा स्युर्जङ्गमा मत्स्यमृगाः सपक्षिणः तेषां दधिक्षीरघृतामिषं वसा स्नेहेषु मज्जा च तथोपदिश्यते सर्वेषां तैलजातानां तिलतैलं विशिष्यते बलार्थे स्नेहने चाग्र्यमैरण्डन्तु विरेचने कटूष्णं तैलमैरण्डं वातश्लेष्महरं गुरु कषायस्वादुतिक्तैश्च योजितं पित्तहन्त्रपि सर्पिस्तैलं वसा मज्जा सर्वस्नेहोत्तमा मताः एषु चैवोत्तमं सर्पिः संस्कारस्यानुवर्तनात् घृतं पित्तानिलहरं रसशुक्रौजसां हितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनम् मारुतग्नं न च श्लेष्मवर्धनं बलवर्धनं त्वच्चमुष्णं स्थिरकरं तैलं योनिविशोधनम् विद्धभग्नाहतभ्रष्ट योनिकर्णशिरोरुजि पौरुषोपचये स्नेहे व्यायामे चेष्यते वसा बलशुक्ररसश्लेष्म मेदो मज्जविवर्धनः मज्जाविशेषतोऽस्नायि च बलकृत्स्नेहने हितः सर्पिः शरदि पातव्यं वसा मज्जा च माधवे तैलं प्रावृषि नात्युष्णशीते स्नेहं पिबेन्नरः वातपित्ताधिको रात्रावुष्णे चापि पिबेन्नरः श्लेष्माधिको दिवा शीते पिबेच्चामलभास्करे अत्युष्णे वा दिवा पीतो वातपित्ताधिकेन वा मूर्च्छां पिपासामुन्मादं कामलां वा समीरयेत् शीते रात्रौ पिबन् स्नेहं नरः श्लेष्माधिकोऽपि वा आनाहमरुचिं शूलं पाण्डुतां वा समृच्छति जलमुष्णं घृते पेयं यूषस्तैलेऽनुशस्यते वसामज्ञोऽस्तु मण्डः स्यात् सर्वेषूष्णमथाम्बुवा ओदनश्च विलेपी च रसो मांसं पयो दधि यवागुः सूपशाकौ च यूषः काम्बलिकः खडः सक्तवस्तिलपिष्टै च मद्यल्लेहास्तथैव च भक्ष्यमभ्यञ्जनं बस्तिस्तथा चोत्तरबस्तयः गण्डूषः कर्णतैलै च नस्तः कर्णाक्षितर्पणं चतुर्विंशतिरित्येताः स्नेहस्य प्रविचारणाः
अच्छपेयस्तु यः स्नेहो न तामाहुर्विचारणां स्नेहस्य स भिषग्दृष्टः कल्पः प्राथमकल्पिकः। रसैश्चोपहितः स्नेहः समासव्यासयोगिभिः षड्भिस्त्रिषष्टिधा संख्यां प्राप्नोत्येकश्च केवलः। एवमेताश्चतुष्षष्टिः स्नेहानां प्रविचारणा ओकर्तुव्याधिपुरुषान् प्रयोज्या जानता भवेत्। अहोरात्रमहः कृत्स्नमर्धाहै च प्रतीक्षते प्रधाना मध्यमा ह्रस्वा स्नेहमात्रा जरां प्रति। इति तिस्रः समुद्दिष्टा मात्राः स्नेहस्य मानतः तासां प्रयोगान् वक्ष्यामि पुरुषं पुरुषं प्रति। प्रभूतस्नेहनित्या ये क्षुत्पिपासा सहा नराः पावकश्चोत्तमबलो येषां ये चोत्तमा बले। गुल्मिनः सर्पदष्टाश्च विसर्पोपहताश्च ये उन्मत्ताः कृच्छ्रमूत्राश्च गाढवर्चस एव च। पिबेयुरुत्तमां मात्रां तस्याः पाने गुणान् शृणु विकारान् शमयत्येषा शीघ्रं सम्यक् प्रयोजिता। दोषानुकर्षिणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रियचेतसाम्। अरुष्कस्फोटपीडका कण्डूपामाभिरर्दिताः कुष्ठिनश्च प्रमीढाश्च वातशोणितिकाश्च ये नातिबह्वाशिनश्चैव मृदुकोष्ठास्तथैव च पिबेयुर्मध्यमां मात्रां मध्यमाश्चापि ये बले। मात्रैषा मन्दविभ्रंशा न चातिबलहारिणी सुखेन च स्नेहयति शोधनार्थे च युज्यते। ये तु वृद्धाश्च बालाश्च सुकुमाराः सुखोचिताः रिक्तकोष्ठत्वमहितं येषां मन्दाग्नयश्च ये ज्वरातिसारकासाश्च येषां चिरसमुत्थिताः स्नेहमात्रां पिबेयुस्ते ह्रस्वां ये चावरा बले। परिहारे सुखा चैषा मात्रा स्नेहनबृंहणि वृष्या बल्या निराबाधा चिरं चाप्यनुवर्तते। वातपित्तप्रकृतयो वातपित्तविकारिणः चक्षुः कामाः क्षताः क्षीणा वृद्धा बालास्तथा बलाः आयुः प्रकर्षकामाश्च बलवर्णस्वरार्थिनः पुष्टिकामाः प्रजाकामाः सौकुमार्यार्थिनश्च ये दीप्त्योजस्मृतिमेधाग्निबुद्धीन्द्रियबलार्थिनः पिबेयुः सर्पिरार्ताश्च दाहशस्त्रविषाग्निभिः। प्रवृद्धश्लेष्ममेधस्काश्चलस्थूलगलोदराः वातव्याधिभिराविष्टा वातप्रकृतयश्च ये बलन्तनुत्वल्लघुतान् दृढतां स्थिरगात्रतां स्निग्धश्लक्ष्णतनुत्वक्तां ये च काङ्क्षन्ति देहिनः कृमिकोष्ठाः क्रूरकोष्ठास्तथा नाडीभिरर्दिताः पिबेयुः शीतले काले तैलं तैलोचिताश्च ये वातातपसहा ये च रूक्षा भाराध्वकर्षिताः संशुष्करेतो रुधिरा निष्पीतकफमेधसः अस्थिसन्धिशिरा स्नायुमर्मकोष्ठमहारुजः बलवान् मारुतो येषां खानि चावृत्य तिष्ठति महच्चाग्निबलं येषां वसासात्म्याश्च ये नराः तेषां स्नेहयितव्यानां वसापानं विधीयते। दीप्ताग्नयः क्लेशसः घस्मराः स्नेहसेविनः वातार्ताः क्रूरकोष्ठाश्च स्नेह्या मज्जानमाप्नुयुः येभ्यो हितो यो यः स्नेहः सपरिकीर्तितः स्नेहनस्य प्रकर्षौ तु सप्तरात्रत्रिरात्रकौ स्वेद्याः शोधयितव्याश्च रूक्षा वातविकारिणः
व्यायाममद्य स्त्रीनित्याः स्नेह्याः स्युर्ये च चिन्तकाः। संशोधनादृते येषां रूक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं शस्तमुत्सन्नकफमेधसाम्। अभिषण्णाननगुदा नित्यमन्दाग्नयश्च ये तृष्णामूर्च्छापरीताश्च गर्भिण्यस्तालुशोषिणः। अन्नद्विषश्छर्दयन्तो जठरामगरार्दिताः दुर्बलाश्च प्रतान्ताश्च स्नेहग्लाना मदातुराः। न स्नेह्या वर्तमानेषु न नस्तो बस्तिकर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगाः सुदारुणाः। पुरीशं ग्रथितं रूक्षं वायुरप्रगुणो मृदुः पक्ताखरत्वं रौक्षं च गात्रस्यास्निग्धलक्षणम्। वातानुलोम्यं दीप्तोऽग्निर्वर्चः स्निग्धमसंहतं मार्दवं स्निग्धता चाङ्गे स्निग्धानामुपजायते। पाण्डुता गौरवं जाड्यं पुरीशस्याविपक्वता तन्द्रीररुचिरुत्क्लेशः स्यादतिस्निग्धलक्षणम्। द्रवोष्णमनभिष्यन्ति भोज्यमन्नं प्रमाणतः नातिस्निग्धमसङ्कीर्णं श्वः स्नेहं पातुमिच्छता। पिबेत् संशमनं स्नेहमन्नकाले प्रकाङ्क्षितः शुद्ध्यर्थं पुनराहारे नैषे जीर्णे पिबेन्नरः। उष्णोदकोपचारी स्याद् ब्रह्मचारी क्षपाशयः शकृन्मूत्रानिलोद्गारानुदीर्णांश्च न धारयेत्। व्यायाममुच्चैर्वचनं क्रोधशोकौ हिमातपौ वर्जयेदप्रवातं च सेवेत शयनासनम्। स्नेहं पीत्वा नरः स्नेहं प्रतिभुञ्जान एव च स्नेहमिथ्योपचाराद्धि जायन्ते दारुणा गदाः। मृदुकोष्ठस्त्रिरात्रेण स्निह्यत्यच्छोपसेवया स्निह्यति क्रूरकोष्ठस्तु सप्तरात्रेण मानवः। गुडमिक्षुरसं अस्तु क्षीरमुल्लोडितं दधि पायसं कृशरां सर्पिः काश्मर्यत्रिफलारसं। द्राक्षारसं पीलुरसं जलमुष्णमथापि वा मद्यं वा तरुणं पीत्वा मृदुकोष्ठो विरिच्यते। विरेचयन्ति नैतानि क्रूरकोष्ठं कदाचन भवति क्रूरकोष्ठस्य ग्रहण्यत्युल्बणानिला। उदीर्णपित्ताल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेच्यो नरः स्मृतः। उदीर्णपित्ता ग्रहणी यस्य चाग्निबलं महत् भस्मीभवति तस्याशु स्नेहः पीतोऽग्नितेजसा। स जग्ध्वा स्नेहमात्रान्तामोजः प्रक्षारयन् बली स्नेहाग्निरुत्तमान् तृष्णां सोपसर्गामुदीरयेत्। नालं स्नेहसमृद्धस्य शमायान्नं सुगुर्वपि सचेत् सुशीतं सलिलन्नासादयति दह्यते। यथैवाशी विषः कक्षमध्यगः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छर्दयेद्भिषक् शीतोदकं पुनः पीत्वा भुक्त्वा रूक्षान्नमुल्लिखेत्। न सर्पिः केवलं पित्ते पेयं सामे विशेषतः सर्वं ह्यनुरजेत् देहं हत्वा संज्ञां च मारयेत्। तन्द्रासोत्क्लेश आनाहो ज्वरस्तम्भो विसंज्ञता कुष्ठानि कण्डुः पाण्डुत्वं शोफार्षांस्यरुचिस्तृषा। जठरं ग्रहणी दोषाः स्थैमित्यं वाक्यनिग्रहः शूलमामप्रदोषाश्च जायन्ते स्नेहविभ्रमात्। तत्राप्युल्लेखनं शस्तं स्वेदः कालप्रतीक्षणं प्रतिव्याधिबलं बुद्ध्वा संसनमेव च। तक्रारिष्टप्रयोगश्च रूक्षपानान्नसेवनं
मूत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले चाहितश्चैव मात्रया न च योजितः स्नेहो मिथ्योपचाराच्च व्यापद्येतातिसेवितः स्नेहात् प्रस्कन्दनै जन्तुस्त्रिरात्रो परतः पिबेत् स्नेहवद्द्रवमुष्णै च त्र्यहं भुक्त्वा रसौदनम् एकाहो परतस्तद्वद् भुक्त्वा प्रच्छर्दनं पिबेत् स्यात्त्वसंशोधनार्थीये वृत्तिः स्नेहे विरिक्तवत् स्नेहद्विषः स्नेहनित्या मृदुकोष्ठाश्च ये नराः क्लेशासहा मद्यनित्यास्तेषामिष्टा विचारणा लावतैत्तिरमायुरहांसवाराः कौक्कुटाः गव्याजौरभ्रमात्स्याश्च रसाः स्युः स्नेहने हिताः यवकोलकुलत्थाश्च स्नेहाः सगुडशर्कराः दाडिमन्दधिसव्योषं रससंयोगसंग्रहः स्नेहयन्ति तिला पूर्वै जग्धाः सस्नेहफाणिताः कृशराश्च बहुस्नेहास्तिलकाम्बलिकास्तथा फाणितं शृङ्गवेरै च तैलै च सुरया सह पिबेद्रूक्षो भृतैर्मांसैर्जीर्णेष्णीयाच्च भोजनं तैलं सुरायामण्डेन वसां मज्जानमेव वा पिबन् सफाणितं क्षीरं नरः स्निह्यति वातिकः धारोष्णं स्नेहसंयुक्तं पीत्वा सशर्करं पयः नरः स्निह्यति पीत्वा वा सरन्दध्नः सफाणितम् पाञ्चप्रसृतिकी पेया पायसो माशमिश्रकः क्षीरसिद्धो बहुस्नेहः स्नेहयेदचिरान्नरम् सर्पिस्तैलवसा मज्जा तण्डुलप्रसृतैः श्रुता पाञ्चप्रसृतिकी पेया पेया स्नेहनमिच्छता शौकरो वा रसस्निग्धः सर्पिर्लवणसंयुतः पीतो द्विर्वासरे यत्नात् स्नेहयेदचिरान्नरम् ग्राम्यानूपौदकं मांसं गुडं दधि पयस्तिलान् कुष्ठी शोथी प्रमेही च स्नेहने न प्रयोजयेत् स्नेहैर्यथार्हन् तान् सिद्धैः स्नेहयेदविकारिभिः पिप्पलीभिर्हरितक्या सिद्धैस्त्रिफलयापि वा द्राक्षामलकयूषाभ्यां दध्ना चाम्लेन साधयेत् व्योषगर्भं भिषक्स्नेहं पीत्वा स्निह्यति तन्नरः यवकोलकुलत्थानां रसाः क्षारः सुरादधि क्षीरसर्पिश्च तत्सिद्धं स्नेहनीयं घृतोत्तमम् तैलमज्जवसासर्पिर्बदरत्रिफलारसैः योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजयेत् गृह्णात्यम्बु यथा वस्त्रं प्रस्रवत्यधिकं यथा यथाग्निजीर्यति स्नेहस्तथा स्रवति चाधिकः यथा वाक्लेद्यमृत्पिण्डमासिक्तं त्वरया जलं स्रवति स्रंसते स्नेहस्तथा त्वरितसेवितः लवणोपहिताः स्नेहाः स्नेहयन्त्यचिरान्नरम् तद्यभिष्यन्द्यरूक्षै च सूक्ष्ममुष्णौ व्यवायि च स्नेहमग्रे प्रयुञ्जीत ततः स्वेदमनन्तरं स्नेहस्वेदोपपन्नस्य संशोधनमथेतरत् तत्र श्लोकः स्नेहाः स्नेहविधिः कृत्स्न व्यापत्सिद्धिः स भेषजा यथा प्रश्नं भगवता व्याहृतै चान्द्रभागिना इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्नेहाध्यायो नाम 13 अध्यायः।